श्री गणेश प्रातः स्मरण स्तोत्रम्। प्रातः स्मरामि गणनाथ मनाथ बंधुं सिंदूरपूर परिशोभितगण्डयुग्मम् उद्दण्ड विघ्न परिखण्डन चण्डदण्ड माखण्डलादिसुरनायक वृंद वन्द्यम्। प्रातर्नमामि चतुरानन वन्द्यमान मिच्छानुकूलमखिलं च वरं ददानम्। तं तुन्दिलं द्विरसना धीपयज्ञसूत्रम् पुत्रं विलासचतुरं शिवयोः शिवाय। प्रातर्भजाम्यभयदं खलु भक्तशोकदा वानलं गणविभुं वरकुञ्जराश्यम्। अज्ञानकाननविनाशनः व्यवाह मुत्साहवर्धनमहं सुतमीश्वरस्य। श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम्। प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्। श्री गणेश प्रातः स्मरण स्तोत्रम्। श्री गणेश प्रातः स्मरण स्तोत्रम्। प्रातः स्मरामि गणनाथ मनाथ बंधुं सिंदूरपूर परिशोभितगण्डयुग्मम् उद्दण्ड विघ्न परिखण्डन चण्डदण्ड माखण्डलादिसुरनायक वृंद वन्द्यम्। प्रातर्नमामि चतुरानन वन्द्यमान मिच्छानुकूलमखिलं च वरं ददानम्। तं तुन्दिलं द्विरसना धीपयज्ञसूत्रम् पुत्रं विलासचतुरं शिवयोः शिवाय। प्रातर्भजाम्यभयदं खलु भक्तशोकदा वानलं गणविभुं वरकुञ्जराश्यम्। अज्ञानकाननविनाशनः व्यवाह मुत्साहवर्धनमहं सुतमीश्वरस्य। श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम्। प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्। श्री गणेश प्रातः स्मरण स्तोत्रम्। श्री गणेश प्रातः स्मरण स्तोत्रम्। प्रातः स्मरामि गणनाथ मनाथ बंधुं सिंदूरपूर परिशोभितगण्डयुग्मम् उद्दण्ड विघ्न परिखण्डन चण्डदण्ड माखण्डलादिसुरनायक वृंद वन्द्यम्। प्रातर्नमामि चतुरानन वन्द्यमान मिच्छानुकूलमखिलं च वरं ददानम्। तं तुन्दिलं द्विरसना धीपयज्ञसूत्रम् पुत्रं विलासचतुरं शिवयोः शिवाय। प्रातर्भजाम्यभयदं खलु भक्तशोकदा वानलं गणविभुं वरकुञ्जराश्यम्। अज्ञानकाननविनाशनः व्यवाह मुत्साहवर्धनमहं सुतमीश्वरस्य। श्लोकत्रयमिदं पुण्यं
सदा साम्राज्यदायकं प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्। श्रीगणेश प्रातः स्मरण स्तोत्रम्। श्रीगणेश प्रातः स्मरण स्तोत्रम्। प्रातः स्मरामि गणनाथ मनाथ बन्धुं सिन्दूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्ड माखण्डलादिसुरनायकवृन्द वन्द्यम्। प्रातर्नमामि चतुरानन वन्द्यमान मिच्छानुकूलमखिलं च वरं ददानं। तं तुन्दिलं द्विरसना धीपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयोः शिवाय। प्रातर्भजाम्यभयदं खलु भक्तशोकदा वानलं गणविभुं वरकुञ्जराश्यम्। अज्ञानकाननविनाशनः व्यवाह मुत्साहवर्धनमहं सुतमीश्वरस्य। श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकं प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्। श्रीगणेश प्रातः स्मरण स्तोत्रम्। श्रीगणेश प्रातः स्मरण स्तोत्रम्। प्रातः स्मरामि गणनाथ मनाथ बन्धुं सिन्दूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्ड माखण्डलादिसुरनायकवृन्द वन्द्यम्। प्रातर्नमामि चतुरानन वन्द्यमान मिच्छानुकूलमखिलं च वरं ददानं। तं तुन्दिलं द्विरसना धीपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयोः शिवाय। प्रातर्भजाम्यभयदं खलु भक्तशोकदा वानलं गणविभुं वरकुञ्जराश्यम्। अज्ञानकाननविनाशनः व्यवाह मुत्साहवर्धनमहं सुतमीश्वरस्य। श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकं प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्। श्रीगणेश प्रातः स्मरण स्तोत्रम्। श्रीगणेश प्रातः स्मरण स्तोत्रम्। प्रातः स्मरामि गणनाथ मनाथ बन्धुं सिन्दूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्ड माखण्डलादिसुरनायकवृन्द वन्द्यम्। प्रातर्नमामि चतुरानन वन्द्यमान मिच्छानुकूलमखिलं च वरं ददानं। तं तुन्दिलं द्विरसना धीपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयोः शिवाय। प्रातर्भजाम्यभयदं खलु भक्तशोकदा वानलं गणविभुं वरकुञ्जराश्यम्।
कुञ्जराश्यम् अज्ञानकाननविनाशनः व्यवाह मुत्साहवर्धनमहं सुतमीश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम् प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान् श्रीगणेश प्रातः स्मरण स्तोत्रम् श्रीगणेश प्रातः स्मरण स्तोत्रम् प्रातः स्मरामि गणनाथ मनाथ बन्धुं सिन्दूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्ड माखण्डलादिसुरनायकवृन्द वन्द्यम् प्रातर्नमामि चतुरानन वन्द्यमान मिच्छानुकूलमखिलं च वरं ददानं तं तुन्दिलं द्विरसना धीपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयोः शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोकदा वानलं गणविभुं वर कुञ्जराश्यम् अज्ञानकाननविनाशनः व्यवाह मुत्साहवर्धनमहं सुतमीश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम् प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान् श्रीगणेश प्रातः स्मरण स्तोत्रम् श्रीगणेश प्रातः स्मरण स्तोत्रम् प्रातः स्मरामि गणनाथ मनाथ बन्धुं सिन्दूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्ड माखण्डलादिसुरनायकवृन्द वन्द्यम् प्रातर्नमामि चतुरानन वन्द्यमान मिच्छानुकूलमखिलं च वरं ददानं तं तुन्दिलं द्विरसना धीपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयोः शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोकदा वानलं गणविभुं वर कुञ्जराश्यम् अज्ञानकाननविनाशनः व्यवाह मुत्साहवर्धनमहं सुतमीश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम् प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान् श्रीगणेश प्रातः स्मरण स्तोत्रम् श्रीगणेश प्रातः स्मरण स्तोत्रम् प्रातः स्मरामि गणनाथ मनाथ बन्धुं सिन्दूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्ड माखण्डलादिसुरनायकवृन्द वन्द्यम् प्रातर्नमामि चतुरानन वन्द्यमान मिच्छानुकूलमखिलं च वरं ददानं तं तुन्दिलं द्विरसना धीपयज्ञसूत्रं
पुत्रं विलासचतुरं शिवयोः शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोकदा वानलं गणविभुं वरकुञ्जराश्यम् अज्ञानकाननविनाशनः व्यवाह मुत्साहवर्धनमहं सुतमीश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकं प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्। श्री गणेश प्रातः स्मरण स्तोत्रम्। श्री गणेश प्रातः स्मरण स्तोत्रम्। प्रातः स्मरामि गणनाथ मनाथ बन्धुं सिन्दूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्ड माखण्डलादिसुरनायकवृन्द वन्द्यम् प्रातर्नमामि चतुरानन वन्द्यमान मिच्छानुकूलमखिलं च वरं ददानं तं तुन्दिलं द्विरसना धीपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयोः शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोकदा वानलं गणविभुं वरकुञ्जराश्यम् अज्ञानकाननविनाशनः व्यवाह मुत्साहवर्धनमहं सुतमीश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकं प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्। श्री गणेश प्रातः स्मरण स्तोत्रम्। श्री गणेश प्रातः स्मरण स्तोत्रम्। प्रातः स्मरामि गणनाथ मनाथ बन्धुं सिन्दूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्ड माखण्डलादिसुरनायकवृन्द वन्द्यम् प्रातर्नमामि चतुरानन वन्द्यमान मिच्छानुकूलमखिलं च वरं ददानं तं तुन्दिलं द्विरसना धीपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयोः शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोकदा वानलं गणविभुं वरकुञ्जराश्यम् अज्ञानकाननविनाशनः व्यवाह मुत्साहवर्धनमहं सुतमीश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकं प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्। श्री गणेश प्रातः स्मरण स्तोत्रम्। श्री गणेश प्रातः स्मरण स्तोत्रम्। प्रातः स्मरामि गणनाथ मनाथ बन्धुं सिन्दूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्ड माखण्डलादिसुरनायकवृन्द वन्द्यम्
प्रातर्नमामि चतुरानन वन्द्यमान मिच्छानुकूलमखिलं च वरं ददानं तं तुन्दिलं द्विरसनाधीपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयोः शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोकदा वानलं गणविभुं वर कुञ्जराश्यम् अज्ञानकाननविनाशन हव्यवाह मुत्साहवर्धनमहं सुतमीश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकं प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्। श्री गणेश प्रातः स्मरण स्तोत्रम्।